अथ श्री एकदन्त शरणागतिस्तोत्रम्। देवर्षय ऊचुः सदात्मरूपं सकलादिभूतं मयायिनं सोऽहमचिन्त्यबोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं मभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। समाधिस्थं हृदि योनिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विशालयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूत स्वमायया सञ्चरितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसन्ध्यं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगत् वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वप्नं तपसा गणेशं सुसिद्ध्यरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया तेन त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयमं प्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रद्दजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः। सदैव सृष्टिप्रकृतिस्वभात तदन्तरे त्वं च विभासि नित्यं धिया प्रदाता गणनाथ एकः तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्या तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाज्ञा त्वदाज्ञया पालक एकविष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रः तमेकदन्तं शरणं व्रजामः।
यदा यया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदा यया शैलगणाः स्थिरा वै तमेकदन्तं शरणं व्रजामः यदा यया शेषधराधरो वै यदा यया मोहप्रदश्च कामः यदा यया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदा यया वाति विभाति वायुः यदा ययाग्निर्जठरादिसंस्थः यदा ययेदं सचराचरं च तमेकदन्तं शरणं व्रजामः यदन्तरे संस्थितमेकदन्तं तदा यया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यः तमेकदन्तं शरणं व्रजामः सुयोगिनो योगबलेन सान्ध्यं प्रकुर्वते कः स्तवनेन स्तोति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः कृत्समद उवाचः एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तुष्टिभावं प्रपद्यैव न नृत्युर्हसंयुतः सतानुवाच प्रीतात्मा देवर्षीणां स्त्वेन वै एकदंस्तो महाभागो देवर्षीन् भक्तवत्सलः एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल वरदोऽहं वृणुतवो दास्यामि मनसि स्फीतं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादिनी राजबन्धादिकं च यत् पठत्वां शृण्वतां नृणां भवेच्च बन्धहीनता एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनादित्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। अथ श्री गणेशस्तोत्रम्। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो
विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिं स्तोत्रं षड्भिस्मार्षः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वां यः फलं लभेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री शनैश्चरस्तोत्रम् विनियोगः। श्रीगणेशाय नमः। अस्य श्री शनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् शनैश्चर प्रीत्यर्थ जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनि पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपन्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुणान् दानै लोहेन नीलाम्बरदानतो वा पीडान्ति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशास्त्वगृहं प्रविष्ट तदीयवारे स नरः सुखी स्यात् गृहागतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषो हरते पिनाकी एकस्त्रिधारिज्ञजुषां मूर्ति तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुबान्धवश्च पठैस्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रु कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। इति श्री ब्रह्माण्डपुराणे श्री शनैश्चरस्तोत्रं सम्पूर्णम्। देवर्षय ऊचुः सदात्मरूपं सकलादिभूतं मयायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं मभेदभेदादिविहीनमाद्यं
हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः समाधिस्थं हृदि योनिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः स्वबिम्बभावेन विशालयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः त्वदीयवीर्येण समर्थभूत स्वमायया सञ्चरितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसन्ध्यं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगत् वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वप्नं तपसा गणेशं सुसिद्ध्यरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः त्वदाज्ञया तेन त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपम् विभिन्नजाग्रन्मयमं प्रमेयं तमेकदन्तं शरणं व्रजामः तदेव जाग्रद्दजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः सदैव सृष्टिप्रकृतिस्वभात तदन्तरे त्वं च विभासि नित्यं धिया प्रदाता गणनाथ एकः तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्या तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाज्ञा त्वदाज्ञया पालक एकविष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रः तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणाः स्थिरा वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुः
यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः यदन्तरे संस्थितमेकदन्तं तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यः तमेकदन्तं शरणं व्रजामः सुयोगिनो योगबलेन सान्ध्यं प्रकुर्वते कः स्तवनेन स्तोति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। कृत्समद उवाचः एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तुष्टिभावं प्रपद्यैव न नृत्युर्हसंयुतः सतानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदंस्तो महाभागो देवर्षिन् भक्तवत्सलः। एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल वरदोऽहं वृणुतवो दास्यामि मनसि स्फीतं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादिनी राजबन्धादिकं च यत् पठत्वां शृण्वतां नृणां भवेच्च बन्धहीनता। एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनादित्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। अथ श्री गणेशस्तोत्रम्। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिं स्तोत्रं षड्भिस्मार्षः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वां यः फलं लभेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः।
अथ श्री शनैश्चरस्तोत्रम् विनियोगः। श्रीगणेशाय नमः। अस्य श्री शनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चर प्रीत्यर्थ जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनि पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किङ्पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपन्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुणान् दानै लोहेन नीलाम्बरदानतो वा पीडान्ति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशास्त्वगृहं प्रविष्ट तदीयवारे स नरः सुखी स्यात् गृहागतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिशो हरते पिनाकी एकस्त्रिधारिज्ञजुषां मूर्ति तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुबान्धवश्च पठैस्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रु कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। इति श्री ब्रह्माण्डपुराणे श्री शनैश्चरस्तोत्रं सम्पूर्णम्। देवर्षय ऊचुः सदात्मरूपं सकलादिभूतं मयायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं मभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। समाधिस्थं हृदि योनिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विशालयुक्तां प्रत्यक्षमायां विविधस्वरूपां
स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः त्वदीयवीर्येण समर्थभूत स्वमायया सञ्चरितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसन्ध्यं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगत् वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वप्नं तपसा गणेशं सुसिद्ध्यरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः त्वदाज्ञया तेन त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपम् विभिन्नजाग्रन्मयमं प्रमेयं तमेकदन्तं शरणं व्रजामः तदेव जाग्रद्दजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः सदैव सृष्टिप्रकृतिस्वभात तदन्तरे त्वं च विभासि नित्यं धिया प्रदाता गणनाथ एकः तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्या तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाज्ञा त्वदाज्ञया पालक एकविष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रः तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणाः स्थिरा वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुः यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः यदन्तरे संस्थितमेकदन्तं तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यः तमेकदन्तं शरणं व्रजामः सुयोगिनो योगबलेन सान्ध्यं
प्रकुर्वते कः स्तवनेन स्तोति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। कृत्समद उवाचः एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तुष्टिभावं प्रपद्यैव न नृत्युर्हसंयुतः। सतानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदंस्तो महाभागो देवर्षीन् भक्तवत्सलः। एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल वरदोऽहं वृणुतवो दास्यामि मनसि स्फीतं। भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकम्। यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः। पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं। भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं। मारणोच्चाटनादिनी राजबन्धादिकं च यत् पठत्वां शृण्वतां नृणां भवेच्च बन्धहीनता। एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनादित्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत्। असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत्। नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। अथ श्री गणेशस्तोत्रम्। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपतिं स्तोत्रं षड्भिः स्मारसः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वां यः फलं लभेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री शनैश्चरस्तोत्रम्। विनियोगः। श्रीगणेशाय नमः। अस्य श्री शनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् शनैश्चर प्रीत्यर्थ जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः
कृष्णः शनि पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किङ्पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपन्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुणान् दानै लोहेन नीलाम्बरदानतो वा पीडान्ति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मः तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशास्त्वगृहं प्रविष्टः तदीयवारे स नरः सुखी स्यात् गृहागतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषो हरते पिनाकी एकस्त्रिधारिज्ञजुषां मूर्ति तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुबान्धवश्च पठैस्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रो कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। इति श्री ब्रह्माण्डपुराणे श्री शनैश्चर स्तोत्रं सम्पूर्णम्। देवर्षय ऊचुः सदात्मरूपं सकलादिभूतं मयायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं मभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। समाधिस्थं हृदि योनिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विशालयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूत स्वमायया सञ्चरितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसन्ध्यं
तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगत् वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वप्नं तपसा गणेशं सुसिद्ध्यरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः त्वदाज्ञया तेन त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपम् विभिन्नजाग्रन्मयमं प्रमेयं तमेकदन्तं शरणं व्रजामः तदेव जाग्रद्दजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः सदैव सृष्टिप्रकृतिस्वभात तदन्तरे त्वं च विभासि नित्यं धिया प्रदाता गणनाथ एकः तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्या तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाज्ञा त्वदाज्ञया पालक एकविष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रः तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणः स्थिरा वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुः यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः यदन्तरे संस्थितमेकदन्तं तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यः तमेकदन्तं शरणं व्रजामः सुयोगिनो योगबलेन सान्ध्यं प्रकुर्वते कः स्तवनेन स्तोति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः कृत्समद उवाचः एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तुष्टिभावं प्रपद्यैव न नृत्युर्हसंयुतः सतानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदंस्तो महाभागो
देवर्षिन् भक्तवत्सलः। एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल वरदोऽहं वृणुतवो दास्यामि मनसि स्फीतं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकम् यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादिनी राजबन्धादिकं च यत् पठत्वां शृण्वतां नृणां भवेच्च बन्धहीनता। एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनादित्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। अथ श्री गणेशस्तोत्रम्। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपतिं स्तोत्रं षड्भिः स्मारसः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वां यः फलं लभेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री शनैश्चरस्तोत्रम्। विनियोगः। श्रीगणेशाय नमः। अस्य श्री शनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् शनैश्चर प्रीत्यर्थ जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनि पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किङ्पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा
पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपन्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुणान् दानै लोहेन नीलाम्बरदानतो वा पीडान्ति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशास्त्वगृहं प्रविष्ट तदीयवारे स नरः सुखी स्यात् गृहागतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषो हरते पिनाकी एकस्त्रिधारिज्ञजुषां मूर्ति तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुबान्धवश्च पठैस्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रो कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। इति श्री ब्रह्माण्डपुराणे श्री शनैश्चर स्तोत्रं सम्पूर्णम्। देवर्षय ऊचुः सदात्मरूपं सकलादिभूतं मयायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं मभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। समाधिस्थं हृदि योनिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विशालयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूत स्वमायया सञ्चरितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसन्ध्यं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगत् वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः।
ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वप्नं तपसा गणेशं सुसिद्ध्यरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया तेन त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयमं प्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रद्दजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः। सदैव सृष्टिप्रकृतिस्वभात तदन्तरे त्वं च विभासि नित्यं धिया प्रदाता गणनाथ एकः तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्या तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाज्ञा त्वदाज्ञया पालक एकविष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रः तमेकदन्तं शरणं व्रजामः। यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणाः स्थिरा वै तमेकदन्तं शरणं व्रजामः। यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः। यदाज्ञया वाति विभाति वायुः यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः। यदन्तरे संस्थितमेकदन्तं तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यः तमेकदन्तं शरणं व्रजामः। सुयोगिनो योगबलेन सान्ध्यं प्रकुर्वते कः स्तवनेन स्तोति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। गृत्समद उवाचः एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तुष्टिभावं प्रपद्यैव न नृत्युर्हसंयुतः सतानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदंस्तो महाभागो देवर्षीन् भक्तवत्सलः। एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल वरदोऽहं वृणुतवो दास्यामि मनसि स्फीतं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं वै दास्यामि स्तोत्रपाठतः
पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादिनि राजबन्धादिकं च यत् पठत्वां शृण्वतां नृणां भवेच्च बन्धहीनता एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनादित्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। अथ श्री गणेशस्तोत्रम्। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिं स्तोत्रं षड्भिस्मार्षः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वां यः फलं लभेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री शनैश्चरस्तोत्रम्। विनियोगः। श्रीगणेशाय नमः। अस्य श्री शनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् शनैश्चर प्रीत्यर्थ जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनि पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपन्तनानि पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुणान् दानै लोहेन नीलाम्बरदानतो वा पीडान्ति मन्त्रैर्निजवासरे च
तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशास्त्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। गृहागतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषो हरते पिनाकी। एकस्त्रिधारिज्ञजुषां मूर्ति तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुबान्धवश्च पठैस्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रो कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। इति श्री ब्रह्माण्डपुराणे श्री शनैश्चर स्तोत्रं सम्पूर्णम्।